श्री उपदेशामृत वाचो वेगम मनसः क्रोध वेगम जिह्वा वेगमुदरोपस्थ वेगम एतान वेगान यो विषहेत धीरः सर्वामपि मां पृथिवीं सशिष्यात् अत्याहारः प्रयासश्च प्रजल्पो नियमाग्रहः जनसंगश्च लोलञ्च सर्वभिर्भक्तिर्विनश्यति उत्साहान्निश्च याध्येर्यात् तत्तत्कर्मा प्रवर्तनात् संज्ञात्यागात् सतो वृत्तिः सर्वभिर्भक्तिः प्रसिध्यति ददाति प्रतिगृह्णाति गुह्यमाख्याति पृच्छति भुङ्क्ते भोजयते चैव षड्विधं प्रीतिलक्षणम् कृष्णेति यस्य गिरितं मनसाद्रियेत दीक्षास्ति चेत प्रणतिभिश्च भजन्तमीशं शुश्रूषया भजनविज्ञमनन्यमन्य निन्दादिशून्य हृदिमीप्सितसंज्ञलब्ध्या दृष्टे हि स्वभावजनितैर्वपुषश्च दोषैर्न प्राकृतत्वमिह भक्तजनस्य पश्येत् गंगां भसाम न खलु बुद्बुदफेन पंकेर ब्रह्मद्रवत्वमपगच्छति नीरधर्मेः श्यात्कृष्ण नाम चरिता दिसिताप्य विद्या पित्योपतप्त रसनस्य नारोचिकानु किन्त्वादरादनुदिनं खलु सैव जुष्टा साध्वी क्रमाद् भवति तद्गदमूलहंत्री तन्नाम रूपचरितादि सुकीर्तनानु स्मृत्यः क्रमेण रसना मनसी नियोज्य तिष्ठन् व्रजे तदनुराग्य जनानुगामी कालं नये दखिलामित्युपदेशसारम् वैकुण्ठाजनितो वरा मधुपुरी तत्रापि रासोत्सवाद् वृन्द्यारण्यमुदारपाणिरमणा तत्रापि गोवर्धनः राधाकुण्डमिहापि गोकुलपतेः प्रेमामृता प्लावनात् कोर्यादस्य विराजतो गिरितटे सेवां विवेकी नकः कर्मिव्यः परितो हरेः प्रियतया व्यक्तिं ययुर्ज्ञानिनस्तेभ्यो ज्ञानविमुक्तभक्तिपरमः प्रेमैर्कनिष्ठास्ततः तेभ्यस्तः पशुपालपङ्कजदृशस्ताभ्यो अपि शाराधिका प्रेष्ठा तद्वदीयं तदीयसरसीतां नाश्रयेत् कः कृती कृष्णः शोच्यः प्रणयवसतिः प्रेयशीभ्योऽपि राधा कुण्डं चाश्य मुनिभिरभितस्तादृगेभ्यवधायि यत्प्रेष्ठैरप्यलमसुलभं किं पुनर्भक्तिभाजाम् तत्प्रेमेदं सुकृदपि शरः स्नातु राविष्करोति